नमः हरिः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् ज्योतिष्टोमम् प्रथमम् ज्योतिष्टोममिति ज्योतिः सोमम् प्रथममुपयन्ति यन्त्यस्मिन् अस्मिन्नेव एव तेन लोके प्रतिष्ठन्ति गोष्टोमम् द्वितीयम् गोष्टोममिति गोस्तोमम् द्वितीयमुपयन्ति यन्त्यन्तरिक्षे अन्तरिक्ष एव तेन प्रतिष्ठन्ति आयुष्टोमम् तृतीयम् आयुष्टोममित्यायुः स्तोमम् तृतीयमुपयन्ति यन्त्यमुष्मिन्नेव तेन लोके प्रतिष्ठन्तीयम् वावज्योतिः ज्योतिरन्तरिक्षम् गौरसौ असावायुः आयुर्यदेतान् उपयन्तीत्युपयन्ति येष्वेव तल्लोकेषु सत्रिणः प्रतिष्ठन्तो यन्ति प्रतिष्ठन्त इति प्रतिष्ठन्तः यन्ति ते सर्गस्तुता विराजम् सर्गस्तुता इति संस्तुताः विराजमिति विराजम् सम्पद्यन्ते द्वे चर्चौ ऋचावति अधिरिच्येते इति रिच्येते एकया गौरतिरिक्तः अतिरिक्त इत्यतिरिक्तः एकयायुः आयुरूणः सुवर्गो वै सुवर्ग इति सुवहागः वै लोको ज्योतिः विराडूर्जम् विराडिति विराट् ऊर्जमेव अवरुन्धते तेन न क्षुधार्तिम् आर्तिमा आर्च्छन्ति ऋच्छन्त्यक्षोधुकाः अक्षोधुका भवन्ति क्षुत्सम्बाधाः क्षुत्सम्बाधा इव क्षुत्सम्बाधा इति क्षुते सम्बाधाः इव हि सत्रिणोऽग्निष्टोमौ अग्निष्टोमावभितः अग्निष्टोमावित्यग्निस्तोमौ अभितः प्रधीतौ प्रधी इति प्रधीता उक्थ्या मध्ये नभ्यम् तदेतत् पर्यद्देवचक्रम् पर्यदिति पर्यत् देवचक्रम् यत् देवचक्रमिति देवचक्रम् यदेतेन षडहेन यन्ति षडहेनेति षड् अहेन यन्ति देवचक्रमेव देवचक्रमिति देवचक्रम् एव समारोहन्त्यरिष्ट्यै समारोहन्तीति समारोहन्ति अरिष्ट्यै ते स्वस्ति समश्नुवते षडहेन यन्ति षडहेनेति षड् अहेन यन्ति षड्वै वा ऋतव ऋतुष्वेव एव प्रतिष्ठन्ति तिष्ठन्त्युभयतो
उभयतो ज्योतिषायन्ति उभयतो ज्योतिषेत्युभयतः ज्योतिषा यन्त्युभयतः उभयत एव सुवर्गे सुवर्गे लोके सुवर्ग इति सुवः ये लोके प्रतिष्ठन्तः प्रतिष्ठन्तो यन्ति प्रतिष्ठन्त इति प्रतिष्ठन्तः यन्ति द्वौ षडहौ भवतः षडहामिति षड् अहौ भवतस्तानि तानि द्वादशाहानि अहानि सम्पद्यन्ते अद्यन्ते द्वादशो वै पुरुषः पुरुषो द्वे सख्यौ द्वे इति द्वे सख्यौ द्वौ बाहु आत्मा बाहु इति बाहु आत्मा च शिरश्च चत्वार्यङ्गानि अङ्गानि स्तनौ द्वादशौ तत्पुरुषमनु पर्यावर्तन्ते त्रयः पर्यावर्तन्त इति आवर्तन्ते त्रयः षडः भवन्ति षडः इति षड् अहाः भवन्ति तान्यष्टादश अष्टादशाहानि अष्टादशेत्यष्टादश अहानि सम्पद्यन्ते पद्यन्ते नवान्यानि अन्यानि अन्यानि नव वै पुरुषे प्राणास्तत् प्राणा इति प्राणाः तत्प्राणानिति प्राणान् अनुपर्यावर्तन्ते चत्वारः पर्यावर्तन्त इति आवर्तन्ते चत्वारः षडः भवन्ति षडः इति षड् अहाः भवन्ति तानि चतुर्विंशतिरहानि चतुर्विंशतिरिति चतुर्विंशतिः अहानि सम्पद्यन्ते पद्यन्ते चतुर्विंशतिरर्धमासाः चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सर इति संवत्सरः संवत्सरमिति संवत्सरम् पर्यावर्तन्ते प्रतिष्ठितः पर्यावर्तन्त इति आवर्तन्ते अप्रतिष्ठितः संवत्सरः अप्रतिष्ठित इत्यप्रतिष्ठितः संवत्सर इति संवत्सरः इति खलु वै बाहुः आहुर्वर्षीयान् प्रतिष्ठाया इति प्रतिष्ठायाः एतावद्वै संवत्सरस्य ब्राह्मणम् संवत्सरस्येति संवत्सरस्य ब्राह्मणं यावन्मासः मासो मासीति मासी एव प्रतिष्ठन्तो यन्ति प्रतिष्ठन्त इति प्रतिष्ठन्तः यन्तीति यन्ति मेषस्त्वापचतैरवतो अवतु लोहितग्रीवश्छागैः लोहितग्रीव इति लोहितग्रीवः छागैः शल्मलिर्वृद्ध्या पर्णो ब्रह्मणा प्लक्षो मेधेन न्यग्रोधश्चमसैः चमसैरुदुम्बरः उदुम्बर ऊर्जा गायत्री छन्दोभिरिति छन्दःभिः त्रिवृत्सोमैः त्रिवृत् स्तोमैरवन्तीः अवन्तीः अवन्ती स्वावन्तो प्रियम् त्वा प्रियाणाम् वरिष्ठमाप्यानाम् निधीनाम् त्वा निधीनामिति निधीनाम् त्वा निधिपतिम् हवामहे निधिपतिमिति निधिपतिम् हवामहे
वसो मम वसो इति वसो ममेति मम कूप्याभ्यः स्वाहा स्वाहा कूल्याभ्यः कूल्याभ्यः स्वाहा स्वाहा विकर्याभ्यः विकर्याभ्यः स्वाहा विकर्याभ्य इति विकर्याभ्यः स्वाहा वट्याभ्यः अवट्याभ्यः स्वाहा स्वाहा खन्याभ्यः खन्याभ्यः स्वाहा स्वाहा ह्रद्याभ्यः ह्रद्याभ्यः स्वाहा स्वाहा सूद्याभ्यः सूद्याभ्यः स्वाहा स्वाहा सरस्याभ्यः सरस्याभ्यः स्वाहा स्वाहा वैशन्तीभ्यः वैशन्तीभ्यः स्वाहा स्वाहा वल्वल्याभ्यः वल्वल्याभ्यः स्वाहा स्वाहा वर्ष्याभ्यः वर्ष्याभ्यः स्वाहा स्वाहा वर्ष्याभ्यः अवर्ष्याभ्यः स्वाहा स्वाहा ह्रादुनीभ्यः ह्रादुनीभ्यः स्वाहा ह्रादुनीभ्य इति ह्रादुनीभ्यः स्वाहा पृष्वाभ्यः पृष्वाभ्यः स्वाहा स्वाहा स्यन्दमानाभ्यः स्यन्दमानाभ्यः स्वाहा स्वाहा स्थावराभ्यः स्थावराभ्यः स्वाहा स्वाहा नादेयीभ्यः नादेयीभ्यः स्वाहा स्वाहा सैन्धवेभ्यः सैन्धवेभ्यः स्वाहा स्वाहा समुद्राभ्यः समुद्रयाभ्यः स्वाहा स्वाहा सर्वाभ्यः सर्वाभ्यः स्वाहा स्वाहेति स्वाहा अध्य स्वाहा अध्य इत्यतेभ्यः स्वाहा वहन्तीभ्यः वहन्तीभ्यः स्वाहा स्वाहा परिवहन्तीभ्यः परिवहन्तीभ्यः स्वाहा परिवहन्तीभ्य इति परिवहन्तीभ्यः स्वाहा समन्तम् समन्तम् वहन्तीभ्यः समन्तमिति समन्तम् वहन्तीभ्यः स्वाहा स्वाहा शीघ्रम् शीघ्रम् वहन्तीभ्यः वहन्तीभ्यः स्वाहा स्वाहा शीभम् शीभम् वहन्तीभ्यः वहन्तीभ्यः स्वाहा स्वाहोग्रम् उग्रम् वहन्तीभ्यः वहन्तीभ्यः स्वाहा स्वाहा भीमम् भीमम् वहन्तीभ्यः वहन्तीभ्यः स्वाहा स्वाहाम्भोभ्यः अम्भोभ्यः स्वाहा अम्भोभ्य इत्यम्भःभ्यः स्वाहा नभोभ्यः नभोभ्यः स्वाहा नभोभ्य इति नभःभ्यः स्वाहा महोभ्यः महोभ्यः स्वाहा महोभ्य इति महःभ्यः स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा यो अर्वन्तम् अर्वन्तम् जिघागुंसति जिघागुंसतितम् तमहि अभ्यमीति अमीति वरुणः वरुण इति वरुणः परो मर्तः मर्तः परः परश्वा श्वेति श्वा अहम् च त्वम् त्वम् च वृत्रहन् वृत्रहन् सम् वृत्रहन्निति वृत्रहन् सम्बभूव बभूव सनिभ्यः सनिभ्यः सनिभ्य इति सनिभ्यः येत्या अराचीवाचित् चिदद्रिवः अद्रिवो नु अद्रिव इत्यद्रिवः अनुनौ नौ शूर शूरमगुंसतैः मगुंसतैः भद्राः भद्रा इन्द्रस्य रातयः रातय इति रातयः अभिकृत्वा कृत्वेन्द्र इन्द्रभूः भूरथ अथ जुमन् जुमन् अथे ते दिव्यक् दिव्यम् महिमानम् महिमानगुम् रजागुंसि रजागुंसीति रजागुंसि स्वेनाहि हि वृत्रम् वृत्रगुम् शवसा शवसा जघन्स जघन्स न शत्रुः शत्रुरन्तम् अन्तम् विविदत् विविदद्युधा युधा ते त इति ते नमो राज्ञे राज्ञे नमः नमो वरुणाय वरुणाय नमः नमो अश्वाय अश्वाय नमः नमः प्रजापतये प्रजापतये नमः प्रजापतये इति प्रजापतये नमोऽधिपतये अधिपतयेऽधिपतिः अधिपतय इत्यधिपतये अधिपतिरसि अधिपतिरित्यधिपतिः अस्यधिपतिम् अधिपतिम् मा अधिपतिमित्यधिपतिम् मा कुरु कुर्वधिपतिः अधिपतिरहम् अधिपतिरित्यधिपतिः अहम् प्रजानाम् भूयासम् प्रजानामिति प्रजानाम् भूय
यासं मां धेहि मयि धेहि उपाकृताय स्वाहा आकृताय स्वाहा आलब्धाय स्वाहा आलब्धायेत्यालब्धाय स्वाहा हुताय स्वाहा स्वाहेति स्वाहा मयो भूर्वातः मयो भूरिति मयः भूः वातो अभिवातो वातुस्राः उस्रा ऊर्जस्वतीरोषधीः ओषधीरा आदिशन्तामिति निशन्ताम् जीवस्वतीर्जीवधन्याः पिबन्तु जीवधन्या इति जीवधन्याः पिबन्त्ववसाय पद्वते रुद्र पद्वत इति पदे रुद्र मृडेति मृड याः सरूपा विरूपा इति सरूपाः विरूपा एकरूपाः विरूपा इति विरूपाः एकरूपा इत्येकरूपाः यासामग्निः अग्निरिष्ट्या नामानि वेदेति वेद या अंगिरसस्तपसा तपसेह इह चक्रस्ताभ्यः पर्जन्यमहि शर्म यच्छेति यच्छ या देवेषु तनुवमैरयन्त यासागं सोमो विश्वारूपाणि वेदेति वेद अस्मभ्यं वयसा अस्मभ्यमित्यस्माभ्यं वयसा पिन्वमानाः प्रजापतिरिति प्रजापतिः इन्द्रगोष्ठे रिरीः गोष्ठ इति गोष्ठे रिरीहीति रिरीः प्रजापतिरिति प्रजापतिः मह्यमेताः एतारराणो विश्वैर्देवैः पितृभिः संविधानः पितृभिरिति पितृभिः संविधान इति संविधानः शिवाः सतीरुपनः नो गोष्ठमिति गोष्ठम् आकः अकस्तासां वयं प्रजयेति प्रजया सगं सदेमेति सदेम इह धृतिः स्वाहा स्वाहेह इह विधृतिः स्वाहा विधृतिरिति विधृतिः स्वाहेह इह रन्तिः स्वाहा स्वाहेह इह रमतिः स्वाहा महीमु ऊषु सुत्रामानमिति सुत्रामानम् किग्यस्विदासीत् आसीत् पूर्वचित्तिः किम् पूर्वचित्तिरिति पूर्वचित्तिः किग्यस्विदासीत् आसीत् बृहद्वयः वय इति वयः किग्यस्विदासीत् आसीत् पिशङ्गिलाभिः स्विदासीत् आसीत् पिलिप्पिलेति पिलिप्पिला द्यौरासीत् आसीत् पूर्वचित्तिरश्वः पूर्वचित्तिरिति पूर्वचित्तिः अश्व आसीत् बृहद्वयः वय इति वयः रात्रिरासीत् पिशङ्गिलाभिः अविरासीत् आसीत् पिलिप्पिलेति पिलिप्पिला कस्वित् एकाकी चरति यः कवो स्विज्जायते पुनरिति पुनः किग्यस्वित् हिमस्य भेषजम् किग्यस्विदावपनम् महत् आवपनमित्यावपनम् महदिति महत् सूर्य एकाकी चरति चन्द्रमाः
चन्द्रमा जायते जायते पुनः पुनरिति पुनः अग्निर्हिमस्य हिमस्य भेषजम् भेषजम् भूमिः भूमिरावपनम् आवपनम् महत् आवपनमित्यावपनम् महदिति महत् पृच्छामि त्वापरम् परमन्तम् अन्तम् पृथिव्याः पृथिव्याः पृच्छामि पृच्छामि त्वा भुवनस्य भुवनस्य नाभिम् नाभिमिति नाभिम् पृच्छामि त्वा वृष्णः वृष्णा अश्वस्य अश्वस्य रेतः रेतः पृच्छामि पृच्छामि वाचः वाचः परमम् परमम् व्योम व्योमेति वि ओम वेदिमाहुः आहुः परम् परमन्तम् अन्तम् पृथिव्याः पृथिव्या यज्ञम् यज्ञमाहुः आहुर्भुवनस्य भुवनस्य नाभिम् नाभिमिति नाभिम् सोममाहुः आहुर्वृष्णः वृष्णा अश्वस्य अश्वस्य रेतः रेतो ब्रह्म ब्रह्मैव एव वाचः वाचः परमम् परमम् व्योम व्योमेति वि ओम अम्बे अम्बालि अम्बाल्यम्बिके अम्बिकेन नमा मानयति नयति नः कश्चन चलेति चल ससस्त्यश्वकः अश्वक इत्यश्वकः सुभगे काम्बीलवासिनि सुभग इति सुभगे काम्बीलवासिनि सुवर्गे काम्बीलवासिनीति काम्बीलवासिनि सुवर्गे लोके स्वर्ग इति सुवहागे लोके प्रोर्ण्वाथाम् ऊर्ण्वाथामित्योर्ण्वाथाम् अहमजानि अजानि गर्भथम् गर्भथमा गर्भथमिति गर्भथम् त्वम् त्वमजासि अजासि गर्भथम् गर्भथमिति गर्भथम् तौ सह चतुरः चतुरः परः परः प्रसारयावहै सारयावः इति सारयावहै वृषावाम् वागम् रेतोधाः रेतोधा रेतः रेतोधा इति रेतः धाः रेतोदधातु दधातूत् वत्सख्योः सख्योर्घृतम् घृतन्धेः धेह्यञ्जिम् अञ्जिमुदञ्जिम् उदञ्जिमनो उदञ्जिमित्युत अञ्जिम् अन्वज अजेत्यज यस्त्रीणाम् स्त्रीणाम् जीवभोजनः जीवभोजनो यः जीवभोजन इति जीवभोजनः य आसाम् बिलधावनः बिलधावन इति बिलधावनः प्रियस्त्रीणाम् स्त्रीणामपीच्यः अपीच्य इत्यपीच्यः य आसाम् कृष्णे लक्ष्मणि सर्दिकृतिम् परावधीत् परावधीदिति परा अवधीत् अम्बे अम्बालि अम्बाल्यम्बिके अम्बिकेन नमा मायभति यभतिकः कश्चन चनेति चन ससस्त्यश्वकः अश्वक इत्यश्वकः ऊर्ध्वामेनाम् एनामुत् उच्छ्रयतात् श्रयताद्वेणुभारम् वेणुभारम् गिरौ वेणुभारमिति वेणुभारम् गिराविव इवेतीव अथा अस्या मध्यमेधताम् एधतागम् शीते वाते पुनन्निव इवेतीव अम्बे अम्बालि अम्बाल्यम्बिके अम्बिकेन नमा मायभति यभतिकः कश्चन चनेति चन ससस्त्यश्वकः अश्वक इत्यश्वकः यद्धरिणी हरिणी यवमत्ति अत्तिन न पुष्टम् पशुमन्यते मन्यते इति मन्यते शूद्रायते यदर्यजारा अर्यजारा न अर्यजारेत्यर्यजारा न पोषाय धनायतीति धनायति अम्बे अम्बालि अम्बाल्यम्बिके अम्बिकेन नमा मायभति यभतिकः कश्चन चनेति चन ससस्त्यश्वकः अश्वक इत्यश्वकः यका शकुन्तिकाहलम् आहलमिति आहलमित्याहलम् इति सर्पतीति सर्पति आहतम् गभे आहतमित्याहतम् गभे पसः पसोनि निजल्गुलीति जल्गुलीति धानिका
तिधानिके तिधानिका अम्बे अम्बायि अम्बाल्यम्बिके अम्बिकेन नमाः मायभति यभतिकः कश्चन चनेति चन ससस्त्यश्वकः अश्वक इत्यश्वकः माता च ते ते पिता पिता च ते ते अग्रम् वृक्षस्य रोहतः रोहत इति रोहतः प्रसुलामि सुलामीति इति ते पिता पिता गभे मुष्टिमतगंसयत् अतगंसयदित्यतगंसयत् दधिक्रावण्णो अकारिषम् दधिक्रावण्ण इति दधिक्रावण्णः अकारिषम् जिष्णोरश्वस्य अश्वस्य वाजिनः वाजिन इति वाजिनः स्वरभिनः नो मुखाकरत् करत्प्रणः न आयोगंसि तारिषत् तारिषदिति तारिषत् आपो हि हेष्ठा सा मयो भुवः मयो भुवस्ताः मयो भुव इति मयः भुवः तानः न ऊर्जे दधातनेति दधातन महेरणाय चक्षसे इति चक्षसे यावः वः शिवतमो रसः शिवतम इति शिवतमः रसस्तस्य तस्य भाजयतेह इह नः न इति नः उषतीरिव इव मातर इति मातरः तस्मा अरङ्गमाम गमामवः वो यस्य क्षयाय जन्मथेति जन्मथ आपो जनयथा च नः न इति नः भूर्भुवः भुवः सुवर्वसवः वसवस्त्वाञ्जन्तु गायत्रेण छन्दसा रुद्रास्त्वाञ्जन्तु त्रैष्टुभेन छन्दसादित्याः आदित्यास्त्वाञ्जन्तु जागतेन छन्दसा यद्वातः वातो अपो अगमदिन्द्रस्य तनुवम् प्रियामिति प्रियाम् एतद्गस्तोतः स्तोतरेतेन पथा पुनः अश्वमा आवर्तयासि नः न इति नः लायी छाची यशो मामा गव्याया एतद्देवाः देवा एतदन्नम् अन्नमद्धि प्रजापते इति प्रजापते यञ्जन्ते ब्रध्रमर्षम् चरन्तम् परिदस्थुषः इति दस्थुषः रोचन्ते रोचना दिवीति दिवि यञ्जन्यस्य अस्य काम्या हरि विपक्षसा हरि इति हरि विपक्षसा विपक्षसे दिवि पक्षसा रथ इति रथे शोणा धृष्णो नृवाहसा धृष्णो इति धृष्णो नृवाहसेति नृवाहसा केतुम् कृण्वन्न केतवे अकेतवे पेशो मर्या अपेशसेत्यपेशसे समुषद्भिरजायथाः उषद्भिरित्युषतेभिः अजायथा इत्यजायथाः प्राणाय स्वाहा प्राणायेति प्राणाय स्वाहा व्यानाय स्वाहा व्यानायेति विअनाय स्वाहा पानाय अपानाय स्वाहा अपानायेत्यपानाय स्वाहा स्नावभ्यः स्वाहा स्नावभ्य इति स्नावभ्यः स्वाहा सन्तानेभ्यः स्वाहा
सन्तानेभ्य इति सन्तानेभ्यः स्वाहा परिसन्तानेभ्यः परिसन्तानेभ्यः स्वाहा परिसन्तानेभ्य इति परिसन्तानेभ्यः स्वाहा पर्वभ्यः पर्वभ्यः स्वाहा पर्वभ्य इति पर्वभ्यः स्वाहा सन्धानेभ्यः सन्धानेभ्यः स्वाहा सन्धानेभ्य इति सन्धानेभ्यः स्वाहा शरीरेभ्यः शरीरेभ्यः स्वाहा स्वाहा यज्ञाय यज्ञाय स्वाहा स्वाहा दक्षिणाभ्यः दक्षिणाभ्यः स्वाहा स्वाहा सुवर्गाय सुवर्गाय स्वाहा सुवर्गायेति सुवहागाय स्वाहा लोकाय लोकाय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा सिताय स्वाहा स्वाहा सिताय असिताय स्वाहा स्वाहाभिहिताय अभिहिताय स्वाहा अभिहितायेत्यभिहिताय स्वाहानभिहिताय अनभिहिताय स्वाहा अनभिहितायेत्यनभिहिताय स्वाहा युक्ताय युक्ताय स्वाहा स्वाहा युक्ताय अयुक्ताय स्वाहा स्वाहा सुयुक्ताय सुयुक्ताय स्वाहा सुयुक्तायेति सुयुक्ताय स्वाहोद्युक्ताय उद्युक्ताय स्वाहा उद्युक्तायेत्युदयुक्ताय स्वाहा विमुक्ताय विमुक्ताय स्वाहा विमुक्तायेति विमुक्ताय स्वाहा प्रमुक्ताय प्रमुक्ताय स्वाहा प्रमुक्तायेति प्रमुक्ताय स्वाहा वञ्चते वञ्चते स्वाहा स्वाहा परिवञ्चते परिवञ्चते स्वाहा परिवञ्चते इति परिवञ्चते स्वाहा संवञ्चते संवञ्चते स्वाहा संवञ्चते इति संवञ्चते स्वाहा अनुवञ्चते अनुवञ्चते स्वाहा अनुवञ्चते इत्यनुवञ्चते स्वाहोद्वञ्चते उद्वञ्चते स्वाहा उद्वञ्चते इत्यनुवञ्चते स्वाहा यते यते स्वाहा स्वाहा धावते धावते स्वाहा स्वाहा तिष्ठते तिष्ठते स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा नामो वै वा एतत् सत्रम् सत्रमासत आसता शृङ्गाः अशृङ्गाः सतीः सतीः शृङ्गानि शृङ्गानि नः नो जायन्ते जायन्ता इति कामेन कामेन तासाम् तासाम् दश दशमासाः मासा निषण्णाः निषण्णा आसन् निषण्णा इति निसन्नाः आसन्नथ अथ शृङ्गानि शृङ्गाण्यजायन्त अजायन्त ताः ता उदतिष्ठन् अतिष्ठन्नरात्स्म अरात्स्मेति इति यथ अथ यासाम् यासान्न नाजायन्त अजायन्त ताः ताः संवत्सरम् संवत्सरमाप्त्वा संवत्सरमिति संवत्सरम् आप्तोत् उदतिष्ठन् अतिष्ठन्नरात्स्म अरात्स्मेति इति यासाम् यासाञ्च चाजायन्त अजायन्त यासाम् यासाञ्च च न ताः ता उभयैः उभयैरुत् उदतिष्ठन् अतिष्ठन्नरात्स्म अरात्स्मेति इति गोसत्रम् गोसत्रम् वै गोसत्रमिति गोसत्रम् वै संवत्सरः संवत्सरो ये संवत्सर इति संवत्सरः य एवम् विद्वागुंसः विद्वागुंसः संवत्सरम् संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्त्युर्ध्रुवन्ति उपयन्तीत्युपयन्ति रुध्रुवन्त्येव एव तस्मात् तू परा वार्षिकौ मासौ पर्त्वा चरति सत्राभिजितम् हि सत्राभिजितमिति सत्राभिजितम् ह्यस्यै अस्यै तस्मात् संवत्सरसदो यत् संवत्सरसद इति संवत्सरसदः यज्ञम् किञ्च गृहे क्रियते तत् तदाप्तमवरुद्धम्
अवरुद्धमभिजितम् अवरुद्धमित्यवरुद्धम् अभिजितम् क्रियते अभिजितमित्यभिजितम् क्रियते समुद्रम् समुद्रम् वै वा एते प्रप्लवन्ते प्लवन्ते ये संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्ति यः उपयन्तीत्युपयन्ति यो वै समुद्रस्य भारम् न पश्यति न वै सः तत उदेति एति संवत्सरो वै संवत्सर इति संवत्सरः वै समुद्रस्तस्य तस्यैतत् एतत् पारय्यत् यदतिरात्रौ ये अतिरात्रावित्यतिरात्रौ य एवं विद्वागुंसः संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्त्यनार्ताः उपयन्तीत्युपयन्ति अनार्ता एवोदृशम् गच्छन्ति उदृशमित्युदृशम् गच्छन्ति इयम् वै पूर्वोऽतिरात्रः अतिरात्रोऽसौ अतिरात्र इत्यतिरात्रः असा उत्तरो मनः उत्तर इत्यतितरः मनः पूर्वो वागुत्तरः उत्तरः प्राणः उत्तर इत्यतितरः प्राणः पूर्वः प्राण इति प्राणः पूर्वोपानः अपान उत्तरः अपान इत्यपानः उत्तरः प्ररोधनम् प्ररोधयित्युत्तरः प्ररोधनम् पूर्वः प्ररोधनमिति प्रारोधनम् पूर्व उदयनमुत्तरः उदयनमित्युदयनम् उत्तरो ज्योतिष्टोमः उत्तर इत्युत्तरः ज्योतिष्टोमो वैश्वानरः ज्योतिष्टोम इति ज्योतिः स्तोमः वैश्वानरोऽतिरात्रः अतिरात्रो भवति अतिरात्र इत्यतिरात्रः भवति ज्योतिरेव पुरस्तात् दधते सुवर्गस्य लोकस्येति सुभागस्य लोकस्यानुख्यात्यै चतुर्विंशः अनुख्यात्यायत्यनुख्यात्यै चतुर्विंशः प्रायणीयः चतुर्विंश इति चतुर्विंशः प्रायणीयो भवति प्रायणीय इति प्रायणीयः भवति चतुर्विंशतिरर्धमासाः चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सरः प्रयन्तः संवत्सर इति संवत्सरः प्रयन्त इति प्रायन्तः एव संवत्सरे प्रति संवत्सर इति संवत्सरे प्रतिष्ठन्ति तस्य त्रीणि च शतानि षष्टिश्च स्तोत्रीयास्तावतीः संवत्सरस्य रात्रयः संवत्सरस्येति संवत्सरस्य रात्रय उभे इत्युभे एव संवत्सरस्य रूपे संवत्सरस्येति संवत्सरस्य रूपे आप्नुवन्ति आपे इति रूपे आप्नुवन्ति ते सज्ञस्थित्या अरिष्ट्यै सज्ञस्थित्या इति संस्थित्यै अरिष्ट्या उत्तरैरहोभिः उत्तरैरित्युत्तरैः अहोभिश्चरन्ति अहोभिरित्यहाभिः चरन्ति षडः भवन्ति षडः इति षट् अहाः भवन्ति षड्वै वा ऋतवः संवत्सर ऋतुषु संवत्सर इति संवत्सरः ऋतुष्वेव संवत्सरे प्रति संवत्सर इति संवत्सरे प्रतिष्ठन्ति गौश्च चायुः आयुश्च च मध्यतः स्तोमौ भवतः संवत्सरस्येति संवत्सरस्य एव तन्मिथुनम् मध्यतो दधति प्रजननाय
प्रजननाय ज्योतिः प्रजननायेति प्रजननाय ज्योतिरभितः अभितो भवति भवति विमोचनम् विमोचनमेव विमोचनमिति विमोचनम् एव तच्छन्दागंसि छन्दागस्येव एव तद्विमोकम् विमोकयन्ति विमोकमिति विमोकम् यन्त्यथो अथो उभयतो ज्योतिषा अथो यत्यथो उभयतो ज्योतिषैव उभयतो ज्योतिषेत्युभयतः ज्योतिषा एव षडहेन षडहेन सुवर्गम् षडहेनेति षडे अहेन सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकयन्ति यन्ति ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्त्यासते आसते केन केन यन्ति यन्तीति देवयानेन देवयानेन पथा देवयानेनेति देवयानेन पथेति इति ब्रूयात् ब्रूयात् छन्दागुंसि छन्दागुंसि वै वै देवयानः देवयानः पन्थाः देवयान इति देवयानः पन्था गायत्री गायत्री दृष्टुप् दृष्टुप्जगति जगति ज्योतिः ज्योतिर्वै वै गायत्री गायत्री गौः गौस्तृष्टुक् तृष्टुगायुः आयुर्जगति जगति यत् यदेते एते स्तोमाः स्तोमा भवन्ति भवन्ति देवयानेन देवयानेनैव देवयानेनेति देवयानेन एव तत्पथा पथा यन्ति यन्ति समानम् समानकम् साम साम भवति भवति देवलोकः देवलोको वै देवलोक इति देवलोकः वै साम साम देवलोकात् देवलोकादेव देवलोकादिति देवलोकात् एव न यन्ति यन्त्यन्या अन्याः अन्या अन्या ऋचः अन्या अन्या इत्यन्याः अन्याः ऋचो भवन्ति भवन्ति मनुष्यलोकः मनुष्यलोको वै मनुष्यलोक इति मनुष्यलोकः वा ऋचः ऋचो मनुष्यलोकात् मनुष्यलोकादेव मनुष्यलोकादिति मनुष्यलोकात् एवान्यमन्यम् अन्यमन्यम् देवलोकम् अन्यमन्यमित्यन्यम् अन्यम् देवलोकमभ्यारोहन्तः देवलोकमिति देवलोकम् अभ्यारोहन्तो यन्ति अभ्यारोहन्त यत्यभि आरोहन्तः यन्त्यभिवर्तः अभिवर्तो ब्रह्मसामम् अभिवर्तयत्यभिवर्तः ब्रह्मसामम् भवति ब्रह्मसाममिति ब्रह्मसामम् भवति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्याभिवृत्त्यै अभिवृत्त्या अभिजित् अभिवृत्त्या इत्यभिवृत्त्यै अभिजिद्भवति अभिजिदित्यभिजित् भवति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्याभिजित्यै अभिजित्यै विश्वजित् अभिजित्या इत्यभिजित्यै विश्वजिद्भवति विश्वजिदिति विश्वजित् भवति विश्वस्य विश्वस्य जित्यै जित्यै मासि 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 पृष्ठानि मासि मासीति मासि मासि पृष्ठान्युप उपयन्ति यन्ति मासि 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 मास्यति ग्राह्याः मासि मासीति मासि मासि अधिग्राह्या गृह्यन्ते अधिग्राह्या इत्यधिग्राह्याः गृह्यन्ते मासि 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 मास्येव मासि मासीति मासि मासि एव वीर्यम् वीर्यम् दधति दधति मासाम् मासाम् प्रतिष्ठित्यै प्रतिष्ठित्या उपरिष्टात् प्रतिष्ठित्या इति प्रतिष्ठित्यै उपरिष्टान् मासाम् मासाम् पृष्ठानि पृष्ठान्युप उपयन्ति यन्ति तस्मात् तस्मादुपरिष्टात् उपरिष्टादोषधयः ओषधयः फलम् फलम् गृह्णन्ति गृह्णन्तीति गृह्णन्ति गावो वै वा एतत् सत्रम् सत्रमासदा आसदा शृङ्गाः अशृङ्गाः सतीः सतीः शृङ्गाणि शृङ्गाणि शिशासन्तीः शिशासन्तीस्तासाः तासाम् दश मासाः मासा निषण्णाः निषण्णा आसन् निषण्णा इति निसन्नाः आसन्नथ अथ शृङ्गाणि शृङ्गाण्यजायन्त अजायन्त ताः
ता अब्रुवन्नरात्स्म अरात्स्मोत् उत्तिष्ठाम तिष्ठामाव अवतम् तं काममरुत्स्महि अरुत्स्महि येन कामेन न्यषदामेति नि असदाम इति तासाम उतो त्वयि वा अब्रुवन्नर्थाः अर्था वा यावतीर्वा वासामहै आसामः एवेमौ इमौ द्वादशौ मासौ संवत्सरं सम्पाद्य संवत्सरमिति संवत्सरं सम्पाद्येति सम्पाद्य उत्तिष्ठाम तिष्ठामेति इति तासां द्वादशे मासि शृङ्गाणि प्रावर्तन्त अवर्तन्त श्रद्धया वा श्रद्धयेति श्रद्धया वा श्रद्धया अश्रद्धया वा अश्रद्धयेत्यश्रद्धया वाताः ता इमायाः यास्तु पराः तूपरा उभयो वावताः ता आध्रुवन्याः याश्च शृङ्गाण्यसन्वन्याः याश्च ऊर्जमवारुन्धत अवारुन्धतेत्यवारुन्धत ऋध्नोति दशसु दशस्विति दशसु उत्तिष्ठन् ऋध्नोति उत्तिष्ठन्नित्युतिष्ठन् ऋध्नोति द्वादशसु यः द्वादशस्विति द्वादशसु य एवं वेद पदेन खलु वै वा एते यन्ति विन्दति खलु वै पदेन यन्तत् तद्वै वा ऋद्धमयनम् तस्मादेतद् गोसनीति गोसनी आरोहस्य स्थाने स्वतेजसा भानि भ्राजस्य स्थाने स्वतेजसा भानि पटरस्य स्थाने स्वतेजसा भानि पतङ्गस्य स्थाने स्वतेजसा भानि स्वर्णरस्य स्थाने स्वतेजसा भानि ज्योतिषीमतस्य स्थाने स्वतेजसा भानि विभासस्य स्थाने स्वतेजसा भानि कश्यपस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवः स्वः आपो वो मिथुनं मानो मिथुनगं ह्रीड्वा हरिः ॐ कल्याणाद्भुतगात्राय कामितार्थ